ఓం శ్రీమాత్రే నమః. ఉమాసహస్రం పంచమ శతకం సప్తదశస్తబకః. పాపవిధూతౌ నిర్మలగంగా తాపనిరాసే చంద్రమరీచిః బర్గపురంధ్రీ హాసకలామే భద్రమమిశ్రం కాపి కరోతు శిష్టకులానాం సమ్మదయిత్రీ దుష్టజనానాం సంశమయిత్రీ కష్టమపారం పాదజుషో మే విష్టపరాజ్ఞీ సా విధునోతు నూతనభాస్వద్బింబనిభాంఘ్రిం శీతలరశ్మిద్వేషిముఖాబ్జం ఖ్యాతవిభూతిం పుష్పశరారేः పూతచరిత్రం योषितमीडे उज्ज्वलतारे व्योम्निलसन्ति सारसबन्धौ भाति तपन्ति शीतलभासा चित्तनकर्त्री पातु कुलं मे विष्टपभर्त्री प्राणमनोवाग्व्यस्तविभूतिर्लोकविधातुः काचन भूतिः पुष्करपृथ्वीपावकरूपा शुष्कमघं नः सा विदधातु इष्टफलानामम्बसमृद्ध्यै कष्टफलानां तत्क्षणधूत्यै चेष्टितलेशो दीप्तितशक्तिं विष्टपभर्त्री त्वामहमीडे भूमिरुहाग्रस्थापितभण्डा द्योमधुपायं पायमजस्रं विस्मृतविश्वो नन्दति मातस्तत्र किल त्वं धाम दधासि कोऽपि सहस्रैरेषमुखानां शेष इतीड्यः पन्नगराजः उद्गिरतीदं यद्वदनेभ्यो देवि तनौ मे तद्वतपासि साकममेये देवि भवत्या प्रातुमहन्ता यावदुदास्या तावदियं तां मूर्छयतीशे पन्नगराजोद्गारजधारा शाम्यति चिन्ता जीवितमस्यामिन्द्रियसत्ताप्यस्तमुपैति याति निरुद्धाः गळदेशे संशयमेषा मातरहन्ता गौरिमहेश प्राणसखी मां पाहि विपन्नां मातरहन्तां सा यदि जीवेदीश्वरि तुभ्यं दासजनस्तामर्पयतेयं त्वत्स्मृतिवीर्यच्छान्तिसमृद्धां मातरहन्तां शुद्धतमां मे आत्मभुजिष्यां कर्तुमिदानीं शान्तधियस्ते कोऽस्ति विकल्पः मन्दरधारीणामृतहेतुर्वासुकिरज्जुर्नामृतहेतुः मन्थनहेतुः सामृतहेतुः सर्वबलात्मा शर्वपुरन्ध्री प्राणिशरीरं मन्दरशैलो मूलसरोजं खच्चपराजः पूर्णमनन्तं क्षीरसमुद्रः पृष्ठगवीणा वासुकिरज्जुः दक्षिणनाडी निर्जरसेना वामगनाडी दानवसेना शक्तिविलासो मन्थनकृत्यं शीर्षजधारा कापि सुधोक्ता कण्ठनिरुद्धे भूरिविषाग्नौ तैजसलिङ्गावासि हरेण त्वद्बलजातं स्वाध्वमृतं को देवि निपीय
प्रेत इह स्यात् येन विभुस्ते माद्यति शर्वो यत्र शिवे त्वं क्रीडसि हृष्टा सम्मदमूलं तं मदमाद्ये वर्धय पुत्रेऽनुग्रहपात्रे यो मदमेधृग्मार्गमुपेक्ष्य स्वर्विभुपूज्ये गर्वसमेतः आहरति श्रीबाह्यसमृद्ध्या नासुरया वासोऽसुर उक्तः तां यति तीव्राफेन निषेवी क्लाम्यति संवित्पत्रनिषेवी भ्राम्यति हालभाण्डनिषेवी श्याम्यति शीर्षद्रावनिषेवी अस्तु विरेके पद्यमफेनं पत्रमजीर्णेष्वस्तु निषेव्यम् अस्तु हितं तदध्यक्षणिमद्यं संसृतिहारी देवी रसस्ते नैवमहन्तस्तत्त्वसमृद्धाः सर्वमदेष्वप्यं भचलन्तु अल्पजनानां मादकवस्तु प्राशनमीशे नाशनमुक्तम् केऽपि यजन्ते यन्मधुमांसैस्त्वां त्रिपुरारैर्जीवितनाथे अत्र न यागो दोषनभागी द्रव्यससङ्गो दुष्यति यष्टा दक्षिणमार्गे सिद्ध्यति भक्तः सव्यसरण्यां सिद्ध्यति वीरः नेश्वरि सव्ये नाप्यपसव्ये सिद्ध्यति दिव्ये त्वध्वनिमौनी नार्चनभारो नापि जपोऽस्यां दिव्यसरण्यां भव्यतमायां केवलमम्बापादसरोजं निश्चलमत्यामृग्यमजस्रं काचिदमूल्या चम्पकमाला वृत्तनिबद्धा मञ्जुलमाला अस्तु गणेशस्येश्वरकान्ता कण्ठविलोला चम्पकमाला इति श्री भगवान् महर्षि रमणास्ते वासिनो वासिष्ठस्य नरसिंहसूनोः गणपतेः कृत उमासहस्रे 17मस्तबकः समाप्तः। ॐ उमायै नमः। ॐ उमायै नमः। ॐ उमायै नमः। ॐ श्रीमात्रे नमः। जय कामाक्षी।